పెట్ట బయట కూర్చొని సెల్ చూసుకుంటాం మీ అమ్మతో మాట్లాడుకుంటూ మాట్లాడుకో సెల్ కూడా అన్నీ వస్తాయి కదా బాగానే చూస్తావు సేట్ బాజ్ మళ్ళీ కాపీ రైట్స్ వస్తాయి ఇప్పుడు కాపీ రైట్స్ వచ్చినందుకే పది రోజుల వరకు రావటం సండే అని పెట్టినంత

कृष्णविवाविवा देव त्रिगुणात्मिके

विति गुणात्मिके गुणात्मक विंदनाशिनी Mampai mu Enggak जी ओ जै जी ओ माता ॐ श्रीं प्रीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्यै नमस्यै नमः ॐ श्रीं ह्रीं क्लें या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता क्लीं श्रीं ॐ ॐ श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता क्लीं श्रीं ॐ ॐ श्रीं क्लीं या देवी सर्वभूतेषु शान्तरूपेण संस्थिता नमस्य नमस्य नमस्यै नमो नमः क्लीं श्रीं मौं ॐ श्रीं क्लीं या देवी सर्वभूतेषु शान्तरूप ओ शी क्लीयादेवी सर्वूतेशु शांतूपेण संस्थिता नमस् नम शै नम शै नमो नम क्ली शीं ओम ओं क्लीमया देवीतेषु शांति संस्थि फैन वस्या रा ओं श्री क्लीया देवी सर्वूतेषु शांति संस्थित नमस्यै नमस्य नमस्ये नमः क्लीं श्रीं ॐ ॐ श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थितां नमस्य नमस्यै नमस्य नमो नमः क्लीं श्रीं ॐ ॐ श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थितां नमस्य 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 नमो नमः क्लीं श्री ओं क्लीम यादेवी सर्वूतेशु शांति संस्थि नमस् नम शै नमस् नमो नम क्ली शीं ओम ओं श्री क्लीम या देवी सर्वूतेषु शांति संस्थिता नमस् नम शै नमस् नमो नम क्ली शीं ओम ओं क्लीम या देवी सर्वूतेषु शांत संस्थित नमस्य नमस्यै नमस्य नमो नमः क्लीं श्रीं ॐ श्रीं क्लीं या देवी सर्वभूतेषु शिवशान्तिरूपेण संस्थितां नमस्य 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 नमो नमः क्लीं श्रीं ॐ श्रीं क्लीं या देवी सर्वभूते शिवशान्तिरूपेण संस्थिताम् नमस्य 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 नमो नमः क्लीं श्रीं ॐ ॐ श्रीं क्लीं देवी सर्वभूतेषु शान्तिरूपेण संस्थितां नमस्य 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 नमो नमः क्लीं श्रीं ॐ ॐ श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थितां नमस्य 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 नमः क्लीं श्रीं ॐ ॐ ॐं क्लीं देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्य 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 नमो नमः क्लीं श्रीं ॐ ॐ श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्य नम शस्यै नमस्य नमो नमः क्लीं श्रीं ॐ ॐ श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्से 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 नमो नम क्लीं श्रीं ओम ओम श्री क्लीम देवी सर्वूतेषु शांति संस्थि नमस्से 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 नमस् नमो नमा क्लीं श्री ऊँ वो श्री क्लीं देवी सर्वूतेषु शांति संस्थित नमस्से नमस्से नमस् नम क्ली श्रीं ओम या देवी सर्वूतेषु शान्तिरूपेण संस्थिता नमस्य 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 नमः क्लीं श्रीं ॐ ॐ श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्यै नमस्य नमस्य नमो नमः क्लीं श्रीं ॐ ॐ श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्य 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 नमो नमः क्लीं श्रीं ॐ ॐ श्रीं क्लीं देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्य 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 नमो नमः क्लीं श्रीं ॐ ॐ श्रीं क्लीं देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्य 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 नमः क्लीं श्रीं ॐं क्लीं यादेवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्य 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 नमो नमः क्लीं श्रीं ॐ ॐ श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्य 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 नमो नमः क्लीं श्रीं ॐ ॐ श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थितां नमस्यस्ये नमस्यस्ये नमस्य नमो नमः क्लीं श्रीं ॐ ॐ श्रीं क्लीं देवी सर्वभूतेषु शान्तिरूपेण संस्थितां नमस्य नमस्यस्ये नमस्यस्ये नमो नमः क्लीं श्रीं ं ॐं श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थितां नमस्य नमस्यै नमस्यै नमो नमः क्लीं श्रीं वों ॐं श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थितां नमसि से नमस्य नमस्य से नमो नमः क्लीं श्रीं वों ॐ श्रीं क्लीं या देवी सर्वभूदिशशान्तिरूपेण संस्थिता नमस्य से नमस्य नमस्य से नमो नमः क्लीं श्रीं यो क्लीं श्रीं वों ॐं श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थितां नमस्य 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 नमो नमः क्लीं श्रीं वों वों श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थितां नमस्य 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 नमः क्लीं श्रीं वों होम स्ट्रीम क्लेम या देवी सर्वभूतेषु शान्ति संस्थिता नमस्य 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 नमो नमः क्लीं श्रीं ॐ ॐ श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थितां नमस्य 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 नमो नमः क्लीं श्रीं ॐ ॐ श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमः नमस्यस्ये नमस्यस्ये नमषस्य नमो नमः क्लीं श्रीं बों ॐ श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्यस्ये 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 नमो नमः ఇండియా కనిపేరు ఆఫ్రికా దక్షిణ అమెరికా అట్లాంటికా దక్షిణ ఆఫ్రికా మరియు అర్జెంటీనా భారతదేశంలో లేదు ఇప్పట్లో ఏమీ లేదు ఇక్కడ గ్రహణం ఎందు చదివినవా మొన్న వచ్చిన జ్ఞానం అప్పుడే చెప్పారు గురువుగారు ఇప్పట్లో లేదు అని ఓం శ్రీం హ్రీం క్లీం ఆం శ్రీం క్లీం దేవి శివ శాంతి రూపీణ సంస్థిత నమస్య శ్రీ నమస్యసి సి ఒక చిన్న పట్టణంలో బాలు అనే అబ్బాయి దగ్గర టైగర్ అనే కోతి ఉండేది కానీ ఆ కోతి అసలు టైగర్లా కాదు పూర్తిగా కామెడీ కింగ్ ఒక ఉదయం బాలు మొబైల్లో అలారం ఆపకుండా నిద్రపోతుంటే కోతి అలారం శబ్దానికి కోపం వచ్చి ఫోన్ తీసుకొని సెల్ఫీ తీసింది అంతటితో ఆగకుండా బాలు టీచర్కి ఈరోజు స్కూల్ బాలు స్కూల్కి లేట్ ఎందుక ఈరోజు బాలు స్కూల్కి లేట్ ఎందుకంటే అతను ఇంకా కళలో లడ్డూలు తింటున్నాడు అని వాయిస్ మెసేజ్ పంపింది బాలు లేచి చూసేసరికి టీచర్ నుంచి లడ్డూలు బాగున్నాయా అని రిప్లై వచ్చింది కోతి ఇంకా నవ్వుతూ ఇంటి పైకప్పు మీద డ్యాన్స్ చేసింది చివరికి బాలు కూడా నవ్వుకుంటూ ఇలాంటి కోతి ఉంటే ఇంట్లో బోర్ అనేది ఉండదు అన్నాడు ను నీత ఏంటంటే నవ్వున్న చోట టెన్షన్ ఉండదు ప్రతిరోజు కొంచెం హాస్య జీవితాన్ని హ్యాపీగా మారుస్తుంది ప్లీజ్ లైక్ చే సబ్స్క్రైబ్ फनी स्टोरी लाइक शेयर सब्सक्राइब करो ना फ्रेंड्स ओम श्री क्लीं या देवी सर्वभूतेषु शांतिरूपेण संस्थिता नमस्य श्री नमस्य श्री नमस्य श्री नमो नमः क्लीं श्रीं ॐ ॐ श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थितां नमस्य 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 नमो नमः क्लीं श्रीं ॐ ॐ श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थितां नमस्यस्ये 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 नमो नमः क्लीं श्रीं ॐ ॐ श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थितां नमस्यस्ये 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 नमो नमः क्लीं श्रीं ॐ ॐ श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्य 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 नमो नमः क्लीं श्रीं ॐ ം ശീം പ്രീം കളീം യാദേവീ സർവൂതീഷു ശാന്തിരൂപേണ സംസ്ഥിത തൊന്ദരകെൽ തൊണ്ടരാവത്ര രാത്രു ആന ഊസ ഓം ശ്രീം പ്രീം കളീം ഓം ശീം മീം കളീം യാദേവീ സർവൂത ശാതിരൂപേണ സംസ്ഥിത नमस्य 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 नमो नमः क्लीं श्रीं ॐ ॐ श्रीं क्लीं या देवी सर्वभूतेषु सर्वभूतेशशान्तिरूपेण संस्थिताम् नमस्य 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 नमो नमः क्लीं श्रीं ॐ ॐ श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थितां नमस्य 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 नमो नमः क्लीं श्रीं ॐ श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमः नमस्य नमस्य नमः क्लीं श्रीं बौं वौं श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थितं नमस्य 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 नमः क्लीं श्रीं ॐं श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थितां नमस्य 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 नमः क्लीं श्रीं ॐ ॐ श्रीं क्लीं या देवी सर्वभूतेषु सर्वभूतेशशान्तिरूपेण संस्थिता नम नमस्य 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 नमो नमः क्लीं श्रीं ॐ ममी ॐ श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थितां नमस्य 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 नमो नमः क्लीं श्रीं ॐ ॐ श्रीं क्लीं या देवी सर्वभूतेषु शान्तिरूपेण संस्थितां नमस्य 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 नमः क्लीं श्रीं ॐ लाइक शेयर सब्सक्राइब लाइक शेयर सब्सक्राइब लाइक शेयर सब्सक्राइब उसे ना मोबाइल ही बाहर लेटने कब लोप लेने अरे कौतुक मोबाइल हूँ नो पब्लिक का बाम इन्हों इंस्टाग्राम की ट्रैक ना रेप लगाओ శ్రీనిత అని చెప్పిన లైవ్లో మాట్లాడాను శ్రీనిత అని చెప్పి అట్లయితే Please like, share, subscribe. Please like, share, subscribe. Yeah, one more person is there. Who is the person? हाय सुमन वह रायो वो पे आ सुमन हाय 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 कमेंट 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 റെസ്റ്ററന്റ് ജനറലർ സണ്ടാ എന്ന് പേർട്ടെ ഇതാണ്ടാ ഉണ്ട്